अथ 20तमः सर्गः। तामार्यगणसम्पूर्णाम् भरतः प्रग्रहाम् सभाम् ददर्श बुद्धिसम्पन्नः पूर्णचन्द्राम् निशामिव। आसनानि यथा न्यायमार्याणाम् विशताम् तदा वस्त्राङ्गरागप्रभया द्योतिता सा सभोत्तमा। सा विद्वज्जनसम्पूर्णा सभा सुरुचिरा तथा अदृश्यत घनापाये पूर्णचन्द्रेव शर्वरी। राज्ञस्त्वप्रकृतिः सर्वाः ससम्प्रेक्ष्य च धर्मवित् इदम् पुरोहितो वाक्यम् भरतम् मृदु चाब्रवीत्। तात राजा दशरथः स्वर्गतो धर्ममाचरन् धनधान्यवतीम् स्फीताम् प्रदाय पृथिवीम् तव। रामस्तथा सत्यवृत्तिः सताम् धर्ममनुस्मरन् नाजहात्पितुरादेशम् शशी ज्योत्स्नामिवोदितः। पित्रा भ्रात्रा च ते दत्तम् राज्यम् निहतकण्टकम् तद्भुङ्क्ष्वमुदितामात्यः क्षिप्रमेवाभिषेचय। उदीच्याश्च प्रतीच्याश्च दाक्षिणात्याश्च केवलाः कोट्यापरान्ताः सामुद्रा रत्नान्युपहरन्तु ते। तच्छ्रुत्वा भरतो वाक्यम् शोकेनाभिपरिप्लुतः जगाम मनसा रामम् धर्मज्ञो धर्मकाङ्क्षया। स बाष्पकलया वाचा कलहंसस्वरो युवा विललापसभा मध्ये जगर्हे च पुरोहितम्। चरितब्रह्मचर्यस्य विद्या स्नातस्य धीमतः धर्मे प्रयतमानस्य को राज्यम् मद्विधो हरेत्। कथम् दशरथाज्जातो भवेद्राज्यापहारकः राज्यम् चाहम् च रामस्य धर्मम् वक्तुमिहार्हसि। ज्येष्ठः श्रेष्ठश्च धर्मात्मा दिलीपनहुषोपमः लब्धुमर्हति काकुत्स्थो राज्यम् दशरथो यथा। अनार्यजुष्टमस्वर्ग्यम् कुर्याम् पापमहम् यदि इक्ष्वाकूणामहम् लोके भवेयम् कुलपांसनः। यद्धि मात्रा कृतम् पापम् नाहम् तदपि रोचये इह स्थो वनदुर्गस्थम् नमस्यामि कृताञ्जलिः। राममेवानुगच्छामि सलाजाद्विपदाम् वरः त्रयाणामपि लोकानाम् राघवो राज्यमर्हति। तद्वाक्यम् धर्मसंयुक्तम् श्रुत्वा सर्वे सभासदः हर्षान्मुमुचुरश्रूणि रामे निहतचेतसः। यदि त्वार्यन्न शक्ष्यामि विनिवर्तयितुम् वनात् वने तत्रैव वत्स्यामि यथार्यो लक्ष्मणस्तथा। सर्वोपायम् तु वर्तिष्ये विनिवर्तयितुम् बलात् समक्षमार्यमिश्राणाम् साधूनाम् गुणवर्तिनाम्। विष्टिकर्मान्तिकाः सर्वे मार्गशोधकदक्षकाः प्रस्थापिता मया पूर्वम् यात्रा च मम रोचते। एवमुक्त्वा तु धर्मात्मा भरतो भ्रातृवत्सलः समीपस्थमुवाचेदम् सुमन्त्रम् मन्त्रकोविदम्। तूर्णमुत्थाय गच्छत्वम् सुमन्त्र मम शासनात् यात्रामाज्ञापय क्षिप्रम् बलम् चैव समानया। एवमुक्तः सुमन्त्रस्तु भरतेन महात्मना प्रहृष्टः सोदिशत्सर्वम् यथा सन्दिष्टमिष्टवत्। ताः प्रहृष्टाः प्रकृतयो बलाध्यक्षा बलस्य च श्रुत्वा यात्राम् समाज्ञप्ताम् राघवस्य निवर्तने। ततो योधाङ्गनाः सर्वा भर्तॄन् सर्वान् गृहे गृहे यात्रागमनमाज्ञाय त्वरयन्ति स्म हर्षिताः। ते हयैर्गोरथैः शीघ्रम् स्यन्दनैश्च मनोजवैः सह योषिद्बलाध्यक्षा बलम् सर्वमचोदयन्। सज्जन्तु तद्बलम् दृष्ट्वा भरतो गुरुसन्निधौ रथम् मे त्वरयस्वेति सुमन्त्रम् पार्श्वतो ब्रवीत्। भरतस्य तु तस्याज्ञाम् परिगृह्य प्रहर्षितः रथम् गृहीत्वोपययौ युक्तम् परमवाजिभिः। स राघवः सत्यधतिः प्रतापवान् ब्रुवन् सुयुक्तम् दृढसत्यविक्रमः। गुरुम् महारण्यगतम् यशस्विनम् प्रसादयिष्यन् भरतो ब्रवीत्तदा।
तूर्णम् तमुत्थाय सुमन्त्रगच्छ बलस्य योगाय बलप्रधानान् आनेतुमिच्छामि हितम् वनस्थम् प्रसाद्य रामम् जगतो हिताय स सूतपुत्रो भरतेन संजगाज्ञापितः सम्परिपूर्णकामः शशास सर्वान् प्रकृतिप्रधानान् बलस्य मुख्यांश्च सुहृज्जनम् च ततः समुत्थाय कुले कुले ते राजन्यवैश्या वृषलाश्च विप्राः अयोयुजन्मुष्ट्ररथान् खरांश्च नागान् हयांश्चैव कुलप्रसूतान् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 82तमः सर्गः।